श्री सद्गुरु चरणारविन्दाभ्यां नमः। अधुना सर्वत्र जगति प्रसरतः जनानां प्राणापायकरस्य कोरोना नामकस्य रोगविशेषस्य निवारणार्थं श्रृंगेरी जगद्गुरु विरचित श्री दुर्गा परमेश्वरी स्तोत्र पारायणं करिष्ये। एतावन्तं समयं सर्वापद्भ्योभिरक्षणं कृत्वा देशस्य परमिदानीं ताटस्थ्यं वहसि दुर्गाम्ब अपराधा बहुशक्कलो पुत्राणां प्रतिपदं भवन्त्येव को वा सहते लोके सर्वांस्तान् मातरं विहायिका। मा भज दुर्गे ताटस्थ्यं पुत्रकेषु दीनेषु के वा गृह्णन्ति सुतान् मात्रा त्यक्तान् वदाम्बिके लोके। इतः परं वा जगदं भजातु देशस्य रोगप्रमुखापदोऽस्य न स्युः तथा कुरु अचलां कृपाम् इति अभ्यर्थनां मे सफलीकुरुष्व। पापहीनजनतावनदक्षाः सन्ति निर्जरवरान कियन्तः पापपूर्णजनरक्षणदक्षां त्वां विना भुवि परां न विलोके।